अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम् बुद्धिर्बलं यशोधैर्यं निर्भयत्वमरोगता अजाड्यं वाक्पटुत्वं च हनूमत्स्मरणात् भवेत् असाध्यः साधकः स्वामिन् असाध्यं तव किं वद रामदूतकृपासिन्धो मत्कार्यं साधय प्रभो रामदूतमहाधीर रुद्रवीर्यसमुद्भव अञ्जनागर्भसम्भूत वायुपुत्र नमोऽस्तु ते श्रीरामहृदयानन्दम् भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्याम् प्रलये मारुतात्मजम् मुख्यप्राणाय भीमाय नमो यस्य भुजान्तरम् नानावीरसुवर्णानाम् निकषास्मायितं बभौ नमस्तेऽस्तु महावीर नमस्ते वायुनन्दन विलोक्यकृपया नित्यम् त्राहि मां भक्तवत्सल आधिव्याधिमहाभीतिम् ग्रहपीडानिवारिणे प्राणान्निहन्त्रे दैत्यानां रामप्राणात्मने नमः कारागृहे प्रयाणे वा सङ्ग्रामे देशविप्लवे ये स्मरन्ति हनूमन्तम् तेषां नास्ति विपत्तथा वज्रदेहाय कालाग्निरुद्रायामित तेजसे ब्रह्मात्रस्तम्भनायास्मै नमस्ते रुद्रमूर्तये मर्कटेशमहोत्साह सर्वशोकविनाशक शत्रून् संहर मां रक्ष श्रियं दासाय देहि मे गोष्पदीकृतवाराशिम् उच्चमस्तकमीश्वरम् ज्ञानमुद्राम् च बिभ्राणम् सर्वालङ्कारभूषितम् अपराजितपिङ्गाक्ष नमस्ते रामपूजित प्रस्थानम् च करिष्यामि सिद्धिर्भवतु मे सदा शुद्धो बुद्धो नित्यमुक्तो युक्ताकारो जयप्रदः प्रणयोमितमायच्च मायातीतो विमत्सरः सर्वकल्याणदातारम् सर्वापद्गणवारकम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम् आंशीकृतमार्तण्डम् गोष्पदीकृतसागरम् ऋणीकृतदशग्रीवम् आञ्जनेयं नमाम्यहम् गोष्पदीकृतवाराशिम् मशकीकृतराक्षसम् रामायण महामाला रत्नम् वन्दे अनिलात्मजम् मनोजवम् मारुततुल्यवेगम् जितेन्द्रियम् बुद्धिमताम् वरिष्ठम् वातात्मजम् वानरयूथमुख्यम् श्रीरामदूतम् शिरसा नमामि उल्लङ्घ्य सिन्धोः सलिलम् सलीलम् यः शोकवह्निम् जनकात्मजायाः आदाय तेनैव ददाह लङ्काम् नमामि तं प्राञ्जलिराञ्जनेयम् आञ्जनेयमतिपाटलाननम् काञ्चनाद्रिकमनीयविग्रहम् पारिजाततरुमूलवासिनम् भावयामि पवमाननन्दनम् यत्र यत्र रघुनामकीर्तनम् तत्र तत्र कृतमस्तकाञ्जलिम् बाष्पवारि परिपूर्णलोचनम् मारुतिम् नमत राक्षसान्तकम् अतुलितबलधामम् स्वर्णशैलाभदेहम् धनुजवनकृशानुम् ज्ञानिनामग्रगण्यम् सकलगुणनिधानम् वानराणावधीशम् रघुपतिवरदूतम् वातजातम् नमामि सर्वारिष्टनिवारकम् शुभकरम् पिङ्गाक्षमक्षापहम् सीतान्वेषणतत्परम् कविवरम् कोटीन्द्रसूर्यप्रभम् लङ्काद्वीपभयङ्करम् सकलदम् सुग्रीवसम्मानितम् देवेन्द्रादितमस्तदेव विनुतम् काकुत्स्थदूतम् भजे
प्रख्यात श्रीरामदूतः पवनतनुभवः पिङ्गलाक्षः शिखावान् सीताशोकापहारी दशमुखविजयी लक्ष्मणः प्राणदाता आनेता भेदजात्रेर्लवनजलनिधेर्लङ्घने दीक्षितो यः वीरश्रीमान् हनुमान् मम मनदिवसन् कार्यसिद्धिं तनोतु। अस्य श्रीहनुमत्सहस्रनामस्तोत्रमहामन्त्रस्य श्रीरामचन्द्रो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीहनुमान् परमात्मा देवता। ॐ ह्रीं श्रीं ह्रां ह्रीं बीजं श्रीरिति शक्तिः विश्वजनरक्षणायेति कवचम् किल किल लघुभूकारिण इति कीलकम् मम सर्वारिष्टनिवारणार्थे जपे विनियोगः ध्यानम् वन्दे विद्युज्ज्वलनविलसद्ब्रह्मसूत्रैकनिष्ठम् कर्णद्वन्द्वे गणकरचिते कुण्डले धारयन्तम् सत्कौवीनम् कपिपदवृतम् कामरूपम् कपीन्द्रम् पुत्रम् वायोरिनसुतसुखदम् वज्रदेहम् वरेण्यम् स्फटिकाभम् स्वर्णकान्तम् दिभुजम् च कृताञ्जलिम् कुण्डलद्वय संशोभिसुखाम्बोजम् मुहुर्मुहुः प्रतप्तस्वर्णवर्णाभम् संरक्तारुणलोचनम् सुग्रीवादियुतम् ध्यायेत् पीताम्बरसमावृतम्। हनुमान् श्रीप्रदो वायुपुत्रो रुद्रो नघोजरः अमृत्युर्वीरवीरश्च ग्रामावासो जनाश्रयः धनदो निर्गुणः शूरो वीरो निधिपतिर्मुनिः पिङ्गाक्षो वरदो वाग्मी सीताशोकविनाशकः शिवः शर्वः परो व्यक्तो व्यक्ताव्यक्तो धराधरः पिङ्गकेशः पिङ्गरोमा श्रुतिगम्यः सनातनः अनादिर्भगवान् देवो विश्वहेतुर्जनाश्रयः आरोग्यकर्ता विश्वेशो विश्वनाथो हरीश्वरः भक्तो रामो रामभक्तः कल्याणः प्रकृतिस्थिरः विश्वम्भरो विश्वमूर्तिर्विश्वाकारश्च विश्ववः विश्वात्मा विश्वसेव्योऽथ विश्वो विश्वहरो रविः विश्वचेष्टो विश्वगम्यो विश्वध्येयकलाधरः प्लवङ्गमः कविश्रेष्ठो ज्येष्ठो विद्यावनेचरः बालो वृद्धो युवा तत्त्वम् तत्त्वगम्यः सुकोह्यजः अञ्जनासूनुरव्यग्रो ग्रामशान्तो धराधरः भूर्भुवः स्वर्महरो लोको जनो लोकस्तपोऽव्ययः सत्यमोङ्कारगम्यश्च प्रणवो व्यापकोमलः शिवो धर्मप्रतिष्ठाता रामेष्टः फल्गुणप्रियः गोष्पदीकृतवाराशिः पूर्णकामो धरापतिः रक्षोघ्नः पुण्डरीकाक्षः शरणागतवत्सलः जानकी प्राणदाता च रक्षः प्राणापहारकः पूर्णसत्त्वः पीतवासा दिवाकरसमप्रभः द्रोणहर्ता शक्तिनेता शक्तिराक्षसमारकः रक्षोघ्नो रामदूतश्च शाकिनी जीवहारकः भूकारः तारादिगर्वः पर्वतभेदनः हेतुमान् प्रांशुबीजम् च विश्वभर्ता जगद्गुरुः जगत्त्राता जगन्नाथो जगदीशो जनेश्वरः जगत्पिता हरिश्रीशो गरुडस्वयभञ्जनः पार्थध्वजो वायुपुत्रो मितपुच्छो मितप्रभः ब्रह्मपुच्छः परब्रह्मा पुच्छो रामेष्ठ एव च सुग्रीवादियुतो ज्ञानी वानरो वानरेश्वरः कल्पस्थायी चिरञ्जीवी प्रसन्नश्च सदाशिवः सन्नतिः सद्गतिर्भुक्तिमुक्तिदः कीर्तिदायकः कीर्तिः कीर्तिप्रदश्चैव समुद्रश्रीप्रदः शिवः उदधिक्रमणो देवः संसारभयनाशनः वार्धिबन्धनकृद्विश्वजेता विश्वप्रतिष्ठितः लङ्कादिः कालपुरुषो लङ्केशगृहभञ्जनः भूतावासो वासुदेवो वसिस्त्रिभुवनेश्वरः श्रीरामदूतः कृष्णश्च लङ्काप्रासादभञ्जकः कृष्णः कृष्णस्तु दशान्तः शान्तिदो विश्वपावनः विश्वभोक्ता च वादीघ्नः ब्रह्मचारी जितेन्द्रियः ऊर्ध्वलोलाङ्गुलीमाली लाङ्गूलहतराक्षसः समीरतनुजो वीरो वीरमारो जयप्रदः जगन्मङ्गलदः पुण्यः पुण्यश्रवणकीर्तनः पुण्यकीर्तिः पुण्यगतिर्जगत्पावनपावनः वेवेशोचितरोधश्च रामभक्तिर्विधायकः ध्याताध्येयो नभः साक्षी एतश्चैतन्यविग्रहः ज्ञानदः प्राणो जगत्प्राणः समीरणः विभीषणप्रियः शूरः पिप्पलाश्रयसिद्धिरः
सुहृत्सिद्धाश्रयः कालः कालभक्षकवर्जितः लङ्केशनिधनस्तायी लङ्कादाहकरीश्वरः चन्द्रसूर्याग्निनेत्रश्च कालाग्निः प्रलयान्तकः कपिलः कपिशः पुण्यराशिर्द्वादशराशिकः सर्वाश्रयो प्रमेयात्मा रेवत्यादिदिवाकरः लक्ष्मणप्राणदाता च सीता जीवनहेतुकः रामध्येया ऋषिकेशो विष्णुभक्तो जटीपरी देवारिदर्पः होता कर्ता हर्ता जगत्प्रभुः नगरग्रामपालश्च शुद्धो बुद्धो निरन्तरः निरञ्जनो निर्विकल्पो गुणातीतो भयङ्करः हनुमांश्च दुराराध्यस्तपः साध्यो मरेश्वरः जानकीघनशोकोत्सदापहर्ता परात्परः वाङ्मयः सदसद्रूपः कारणं प्रकृतेः परः भाग्यतो निर्मलो नेता पुच्छलङ्काविदाहकः उच्चबद्धया दुधानो यातुधानरिपुप्रियः छायापहारी भूतेशो लोकेशः सद्गतिप्रदः लपङ्गमेश्वरः क्रोधः क्रोधसंरक्तलोचनः क्रोधहर्ता भक्ता भयवरप्रदः भक्तानुकम्पी विश्वेशः पुरुभूतः पुरन्दरः अग्निर्विभावसुभास्वान्यमो निर्वृतिरेव च वरुणो वायुगतिमान् वायुः कौबेर ईश्वरः रविश्चन्द्रः कुजः सौम्यो गुरुस्ताव्यो शनैश्चरः राहुः केतुर्मरुद्धोता धाता हर्ता समीरजः मशकीकृतदेवानिर्दैत्यादिमधुसूदनः कामः क्रमिकामकालः कपिलो विश्वजीवनः भागीरथीपदाम्बोजः सेतुबन्धविशारदः स्वाहा स्वधा हविः हव्यगव्यप्रकाशकः स्वप्रकाशो महावीरो लघुश्चामितविक्रमः प्रलीनोड्डीनगतिमान् सद्गतिः पुरुषोत्तमः जगदात्मा जगद्योनिर्जगदन्तो ह्यनन्तकः विपाप्मा विश्वलङ्कश्च महान् महदहङ्कृतिः खं वायुः पृथिवीत्यापो वह्निर्दिक्पाल एव च क्षेत्रज्ञः क्षेत्रपालश्च पल्लवीकृतसागरः हिरण्मयः पुराणश्च केचरो भूचरो मनुः हिरण्यगर्भः सूत्रात्मा राजराजो विशाम्पतिः वेदान्तवेद्योद्गीतश्च वेदवेदाङ्गपारगः प्रतिग्रामस्थितः साध्य स्फूर्तिदाता गुणाकरः नक्षत्रवाली भूतात्मा सुरभिः कल्पपादपः चिन्तामणिर्गुणनिधिः प्रजापतिरनुत्तमः पुण्यश्लोकः पुरारातिर्ज्योतिष्मान् शार्वरीपतिः किलिकिल्यारवत्रस्तभूतप्रेतपिशाचकः ऋणत्रयः सूक्ष्मस्थूलः सर्वगतः पुमान् अपस्मारः रस्मर्ता श्रुतिर्गाथा स्मृतिर्मनुः स्वर्गद्वारः प्रजाद्वारो मोक्षद्वारः कपीश्वरः नादरूपः परब्रह्मा ब्रह्म ब्रह्मा पुरातनः एको नैको जनः शुक्लः स्वयं ज्योतिरनाकुलः ज्योतिर्ज्योतिरनादिष्ट सात्विको राजसत्तमः तमोहर्ता निरालम्बो निराकारो गुणाकरः गुणाश्रयो गुणमयो बृहत्कायो बृहद्यशाः बृहद्धनुर्बृहत्पालो बृहन्मूर्धा बृहत्स्वनः बृहत्कर्णो बृहन्नासो बृहन्नेत्रो बृहद्गलः बृहद्गतिर्बृहत्सेव्यो बृहल्लोकफलप्रदः बृहच्छक्तिर्बृहद्वाञ्छा फलदो बृहदीश्वरः बृहल्लोकनुतो द्रष्टा विद्यादाता जगद्गुरुः देवाचार्यः सत्यवादी ब्रह्मवादी कलाधरः सप्तपाताळगामी च मलयाचलसंश्रयः उत्तराशास्थितश्रीलो दिव्यौषधवशः खगः शाखामृगः कवीन्द्रश्च पुराणः श्रुतिसञ्जरः चतुरो ब्राह्मणो योगी योगगम्यः परात्परः अनादिनिधनो व्यासो वैकुण्ठः पृथिवीपतिः पराजितो जितारातिः सदानन्दश्च ईशिता गोपालो गोपतिर्गोप्ता कलिः कालः परात्परः मनोवेगी सदा योगी संसारभयनाशनः तत्त्वदाता च तत्त्वज्ञस्तत्त्वं तत्त्वप्रकाशकः शुद्धो बुद्धो नित्यमुक्तो युक्ताकारो जयप्रदः प्रलयो विदमायश्च मायातीतो विमत्सरः मायानिर्जितरक्षश्च मायानिर्मितविष्टपः मायाश्रयश्च निर्लेपो मायानिर्वञ्चकः सुखः सुखी सुखप्रदो नागो महेशकृतसंस्तवः महेश्वरः सत्यसन्धः शरभः कलिपावनः रसोरसज्ञः सम्मानस्तपश्चक्षुश्च भैरवः घ्राणो गन्धस्पर्शनञ्च स्पर्शोऽहङ्कारमानदः नेति नेतीति गम्यश्च वैकुण्ठभजनप्रियः गिरीशो गिरिजाकान्तो दुर्वासाः कविरङ्गिराः भृगुर्वसिष्ठश्च वनस्तुम्बुरुर्नारदो मलः विश्वक्षेत्रं विश्वबीजं विश्वनेत्रश्च विश्वपः याजको यजमानश्च पावकः पितरस्तथा श्रद्धा बुद्धिः क्षमा तन्द्रा मन्त्रो मन्त्रयुतस्वरः राजेन्द्रो भूपतिः कण्ठमाली संसारसारथिः नित्यः सम्पूर्णकामश्च भक्तकामदुःखमः
गणपः कीशपो भ्राता पिता माता च मारुतिः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् कामजित्कामदहनः कामः काम्यफलप्रदः मुद्राहारी च दक्षोघ्नः क्षितिभारहरो फलः नखदंष्ट्रायुधो विष्णुभक्तो भजवरप्रदः दर्पः दर्पदो धृप्तः शतमूर्तिरमूर्तिमान् महानिधिर्महाभोगो महाभागो महार्थदः महाकारो महायोगी महातेजा महाद्युतिः महाकर्मा महानादो महामन्त्रो महामतिः महाशयो महोदारो महादेवात्मको विभुः रुद्रकर्मा क्रूरकर्मा रत्ननाभकृतागमः अण्डोऽधिलङ्घनिः सिंहो नित्यो धर्मप्रमोदनः विजिताविक्रो जयः सामो विजयो वायुवाहनः जीवदाता सहस्रांशुर्मुकुन्दो भूरिदक्षिणः सिद्धार्थसिद्धिरः सिद्धसङ्कल्पः सिद्धिहेतुकः सप्तपातालभरणः सप्तर्षिगणवन्दितः सप्ताब्धिसङ्गमो वीरः सप्तद्वीपोरुमण्डलः सप्ताङ्गराज्यसुखदः सप्तमातृनिषेवितः सप्तलोकैकमकुटः सप्तहोतास्वराश्रयः सप्तच्छन्दोनिधिः सप्तछन्दः सप्तजनाश्रयः सप्तसामोपगीतश्च सप्तपातालसंश्रयः मेधावी कीर्तिरशोकहारी दौर्भाग्यनाशनः सर्ववश्यकरो भर्गो दोषघ्नः पुत्रपौत्रदः प्रतिवादिमुखस्तम्भो दुष्टचित्तप्रसादनः पराभिचारशमनो दुःखग्नो बन्धमोक्षदः नवद्वारपुराधारो नवद्वारनिकेतनम् नरनारायणस्तुत्यो नरनाथो महेश्वरः मेखलीकवची खड्गीभ्रायुष्णुर्विष्णुसारथिः बहुयोजनविस्तीर्णपुच्छः पुच्छहतासुरः दुष्टग्रहनिघन्ता च पिशाचग्रहघातुकः बालग्रहविनाशी च धर्मो नेता कृपाकरः उग्रकृत्योग्रवेगश्च उग्रनेत्रः शतक्रतुः शतमन्युस्तुतस्तुत्यस्तुतिस्तोता महाबलः समग्रगुणशाली च व्यग्रो रक्षो विनाशकः रक्षोघ्नहस्तो ब्रह्मेश श्रीहरो भक्तवत्सलः मेघनादो मेघरूपो मेघवृष्टिनिवारकः मेघजीवनहेतुश्च मेघश्यामः परात्मकः समीरतनयो बोद्धा तत्त्वविद्याविशारदः अमोघो मोघवृद्धिश्च इष्टदो निष्टनाशकः अर्थोऽनर्थावहारी च समर्थो रामसेवकः अर्थी धन्यः सुरारातिः पुण्डरीकाक्ष आत्मभूः सङ्कर्षणो विशुद्धात्मा विद्याराशिसुरेश्वरः अचलोद्धारको नित्यस्येतु कृद्रामसारथिः आनन्दः परमानन्दो मत्स्यः पूर्वो निधिः शमः वराहो नारसिंहश्च वामनो जमदग्निजः रामः कृष्णः शिवो बुद्धिः कल्की रामाश्रयो हरः नन्दी भृङ्गी च चण्डी च गणेशो गणसेवितः सर्वाध्यक्षः सुराध्यक्षो विश्रवो जगतां पतिः जगन्नाथः कविश्रेष्ठः सर्वाभासः सदाश्रयः सुग्रीवादिस्तुतः शान्तः सर्वकर्माप्लवङ्गमः नखदारितरक्षश्च नखायुधविशारदः कुशलः सुखनः शेषो वासुकिस्तक्षकः स्मरः स्वर्णवर्णो बलाढ्यश्च रामपूज्यो घनाशनः कैवल्यदीपः कैवल्यो गरुडः पन्नगो गुरुः किल्यारावः तारातिर्वः पर्वतभेदनः वज्राङ्गो वज्रवेगश्च भक्तो वज्रनिवारकः नखायुधो मणिग्रीवो ज्वालामाली च भास्करः प्रौढप्रतापस्तवनो भक्ततापनिवारकः शरणं जीवनं भोक्ता नानाचेष्टोऽह्यचञ्चलः सुखस्थोष्टाह्यः दुःखशमनः पवनात्मजः पावनः पवनः कान्तो भक्तागः सहरो बलः मेघनादरिपुर्मेघनादसंहृतराक्षसः क्षरोक्षरो विनीतात्मा वानरेशः सताङ्गतिः श्रीकण्ठः शितिकण्ठश्च सहायः सहनायकः अस्तूलस्तु ननुर्भर्गो देवः संहृतिनाशनः अध्यात्मविद्यासारश्च अध्यात्मकुशलः सुधीः अकल्मष सत्यहेतुः सत्यगः सत्यगोचरः सत्यगर्भः सत्यरूपः सत्यं सत्यपराक्रमः अञ्जनाप्राणलिङ्गश्च वायुवंशोद्भवः सुधीः भद्ररूपो रुद्ररूपः सुरूपश्चित्ररूपधृत् मैनाकवन्दितः सूक्ष्मदर्शनो विजयो जयः क्रान्तदिङ्मण्डलो रुद्रः प्रकर्वीकृतविक्रमः कम्बुकण्ठः प्रसन्नात्मा ह्रस्वनासो मृगोदरः लम्बोष्ठः कुण्डली चित्रमाली योगविदाम्बरः विमश्चित्कपिलानन्दविग्रहोऽनन्यशासनः फल्गुनीसूनुरव्यग्रो योगात्मा योगतत्परः योगवेद्यो योगकर्ता योगयोनिर्दिगम्बरः अकारादिक्षकारान्तवर्णनिर्मितविग्रहः कुलूखलवृहसिंहः संहृतः परमेश्वरः श्लिष्टजङ्गश्लिष्टजानुश्लिष्टपाणिशिखाधरः सुशर्मामितशर्मा च नारायणपरायणः विष्णुर्भविष्णोरोतिष्णुर्घटिष्णुस्तानुरेव च
हरिरुद्राणकृद्वृक्षकम्पनो भूमिकम्पनः गुणप्रवाहसूत्रात्मा भीतरागस्तुतिप्रियः नागकन्याभयध्वंसी रुक्मवर्णः कपालभृत् अनाकुलो भयोपायो नवायो वेदपारगः अक्षरः पुरुषो लोकनाथो रक्षः प्रभुर्दृढः अष्टाङ्गयोगफलभुक् सत्यसन्धः पुरुष्टुतः श्मशानस्थाननिलयः प्रेतविद्रावणक्षमः पञ्चाक्षरपरः पञ्चमातृको रञ्जनध्वजः योगिनी वृन्दवन्द्यश्च शत्रुघ्नोऽनन्तविक्रमः ब्रह्मचारीन्द्रियरिपुर्धृतदण्डो दशात्मकः अप्रपञ्चः सदाचारः शूरसेनविदारकः वृद्धः प्रमोदश्चानन्दः सप्तजिह्वापतिध्वरः नवद्वारपुराधारः प्रत्यग्रः सामगायकः षट्चक्रधामा स्वर्लोको भजहृन्मानदो मदः सर्ववश्यकरः शक्तिर्नेता चानन्तमङ्गलः अष्टमूर्तिधरो नेता विरूपस्वरसुन्दरः धूमकेतुर्महाकेतुः सत्यकेतुर्महारथः नन्दिप्रियस्वतन्त्रश्च मेखली समरप्रियः लोहाङ्गः सर्वविद्धन्वी शर्करः शर्व ईश्वरः फलभुक्फलहस्तश्च सर्वकर्मफलप्रदः धर्माध्यक्षो धर्मफलो धर्मो धर्मप्रदोऽर्थदः पञ्चविंशतितत्त्वज्ञस्तारकब्रह्मतत्परः त्रिमार्गवसतिर्भीमः सर्वदुःखनिबर्हणः ऊर्जस्वान्निर्गलः शूली माली गर्भो निशाचरः खड्गाम्बरधरो रक्तो रक्तमाला विभूषणः वनमाली शुभाङ्गश्च श्वेतश्वेताम्बरो युवा जयो जयपरीवारः सहस्रवदनः कविः शाकिनी डाकिनी यक्षरक्षो भूतौघभञ्जनः सद्यो जातः कामगतिर्ज्ञानमूर्तिर्यशस्करः शम्भुतेजाः सार्वभौमो विष्णुभक्तप्लवङ्गमः चतुर्नवतिमन्त्रज्ञः पौलस्य बलदर्पः सर्वलक्ष्मीप्रदः श्रीमानङ्गदप्रियईडितः स्मृतिर्बीजम् सुरेशानः संसारभयनाशनः उत्तमश्रीपरिवारः श्रीभूदुर्गा च कामधृक् सदा गतिर्मातरिष्वा रामपादाब्जषट्पदः नीलप्रियो नीलवर्णो नीलवर्णप्रियः सुहृत् रामदूतो लोकबन्धुरन्तरात्मा मनोरमः श्रीरामध्यानकृद्वीरः सदा किं पुरुषस्ततः रामकार्यान्तरङ्गश्च शुद्धिर्गतिरनामयः पुण्यश्लोकः पदानन्दः परेशः प्रियसारथिः लोकस्वामी मुक्तिदाता सर्वकारणकारणः महाबलो महावीरः पारावारगतिर्गुरुः समस्तलोकसाक्षी च समस्तसुरवन्दितः सीतासमेत श्रीरामपादसेवाधुरन्धरः श्रीरामपादसेवाधुरन्धर ॐ नमः इति नाम्नां सहस्रेण स्तुतो रामेण वातभूः उवाच तं प्रसन्नात्मा सन्ध्यायात्मानमव्ययम् साम्राज्यसुखसम्पत्तिदायकं जपतां नृणाम् य इदं पठते नित्यं पाठयेद्वा समाहितः सर्वाङ्गावानवाप्नोति वायुपुत्रप्रसादतः स्वर्गमोक्षमवाप्नोति रामचन्द्रप्रसादतः किमत्र बहुनोक्तेन नान्यथा नामभाषितम् यदीच्छत्प्रत्यहं द्रष्टुं पयोक्तव्योऽयमद्भुतम् कार्यसम्मोहमत्यर्थं सत्यं सत्यं वचो मम कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि हनुमद्भुजङ्गम् प्रपन्नाङ्गरागं प्रभाकाञ्चनाङ्गम् जगद्भीतिशौर्यं कुशालाद्रिधैर्यम् तृणीभूतहेतिं रणोद्यद्विभूतिम् भजे वायुपुत्रं पवित्राब्जमित्रम् भजे रामरम्भावली नित्यवासम् भजे बालभानुप्रभाचारुभासम् भजे चन्द्रिकाकुङ्गमन्दारहासम् भजे सन्ततं रामभूपालदासम् भजे लक्ष्मणप्राणरक्षादिदक्षम् भजे तोषितानेकगीर्वाणपक्षम् भजे घोरसङ्ग्रामसीमाहताक्षम् भजे नाम रामामि सम्प्राप्तरक्षम् कलालाट्टहासं क्षितिक्षिप्तपादम् कनक्रान्तभृङ्गम् कटिस्थोरुजङ्घम् नियत्याप्तकेशम् भुजाश्लेषितास्मम् जय श्रीसमेतम् भजे रामदूतम् शरद्बालघातभ्रमच्चक्रवाकम् कठोराट्टहासम् प्रभिन्नाब्जजाण्डम् महासिंहनादाद्विशीर्णत्रिलोकम् भजे चाञ्जनेयम् प्रभुम् वज्रकायम् नने भीषणे मेघनाथे सनाथे सरोषं समारोपिते मित्रमुख्ये खगानाङ्गनानां सुराणां च मार्गे नटन्तं महान्तं हनुमन्तमीरे करद्रत्नजम्भारितम्बोलिधारा कलद्दन्तनिर्धूतकालोकदन्तम् पताकादधीताभ्यभूताधिवासम् प्रलक्षोणिताक्षं भजे पिङ्गलाक्षम्
महाग्राहपीडाम् महोत्पादपीडाम् महालोकपीडाम् महातीव्रपीडाम् हरन्त्याशुते पादपद्मानुरक्ता नमस्ते कविश्वेष्ठरामप्रियाय सुधा सिन्धुमुल्लङ्घ्य नागप्रदीप्ताः सुधाचौषधीस्था प्रगुप्तप्रभावाः क्षणेद्रोणशैलस्य पृष्ठे प्ररूढाः त्वया वायुसूनोऽखिलानीयगब्धाः समुद्रम् तरङ्गादिरौद्रम् विनिद्रम् विलङ्घ्योरुजङ्गास्तुतो मत्यसङ्घैः निरातङ्गमाविश्य लङ्काम् विशङ्को भवानेव सीतादिशोकापहानि महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वम् निजम् राघवस्य कथम् ज्ञायते मादृशे नित्यमेव प्रसीद प्रभो मारुते ते नमस्ते नमस्ते महासत्त्ववाहाय तुभ्यम् नमस्ते महावज्रदेहाय तुभ्यम् नमस्ते सदा पिङ्गलाक्षाय तुभ्यम् नमस्ते सदा रामभक्ताय तुभ्यम् नमस्ते सदा ब्रह्मचर्याय तुभ्यम् नमस्ते सदा वायुपुत्राय तुभ्यम् नमस्ते सदा पिङ्गलाक्षाय तुभ्यम् नमस्ते सदा रामभक्ताय तुभ्यम् हनूमद्भुजङ्गप्रयातम् प्रभाते प्रदोषेऽपि वाचार्धरात्रेऽपि मध्यः पठन् भक्तियुक्तप्रमुक्ताघजालः नमः सर्वदा रामभक्तिम् प्रयाति हनूमत्पञ्चरत्नम् वीताखिलविषयेच्छम् जातानन्दाश्रुपुलकमत्यच्छम् सीतापतिदूताद्यम् मातात्मजम् अद्य भावये हृद्यम् तरुणारुणमुखकमलम् करुणारसपूरपूरितापाङ्गम् सञ्जीवनमाशासे मञ्जुलमहिमानम् अञ्जनाभाग्यम् शम्बरवैरिशरादिगम् अम्बुजलविपुललोचनोदारम् कम्बुकलमलिनदिष्टम् बिम्बोज्ज्वलितोष्टम् एकमवलम्बे दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्तिः दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः वानरनिकराध्यक्षम् दानवकुलकुमुदरविकरसदृक्षम् दीनजनावनदीक्षम् पवनतपः पाकपुञ्जम् अद्राक्षम् एतत्पवनसुतस्य स्तोत्रम् यः पठति पञ्चरत्नाख्यम् चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग् भवति श्रीहनूमदष्टकम् श्रीरघुराजपदाब्जनिकेतन पङ्कजलोचन मङ्गलराशे चण्डमहाभुजदण्डसुरारिविखण्डन पण्डित पाहि दयालो पातकिनं च समुद्धर मां महतां हि सतामपि मानमुदारम् त्वां भजतो मम देहि दयाघन हे हनुमत्स्वपदाम्बुजदास्यम् संसृतितापमहानलदग्धतनूरुहमर्मतनोरतिवेलम् पुत्रधनस्वदनात्मगृहादिषु सकमते रति किल्बिषमूर्तेः येन चिदप्यमलेन पुराकृतपुण्यसु पुञ्जलवेन विभो वै त्वां भजतो मम देहि दयाघन हे हनुमत्स्वपदाम्बुजदास्यम् संसृतिकूपमनल्पमखौघनिदाघनिदानमजश्रमशेषम् प्राप्य सुदुःखसहस्रभुजङ्गविषैकसमाकुल सर्वतनोर्मे घोरमहाकृपणापदमेव गतस्य हरे पतितस्य भवाब्धौ त्वां भजतो मम देहि दयाघन हे हनुमत्स्वपदाम्बुजदास्यम् संसृतिसिन्धुविशालकरालमहाबलकालझषाग्रसनात्तम् व्यग्रसमग्रधियम् कृपणम् च महामदनक्रसुचक्रहृतासुम् कालमहारसनोर्मिनिपीडितमुद्धर दीनमनन्यगतिम् माम् त्वां भजतो मम देहि दयाघन हे हनुमत्स्वपदाम्बुजदास्यम् संसृतिघोरमहागहने चरतो मनिरञ्जितपुण्यसुमूर्तेः मन्मथ भीकरघोरमहोग्रमृगप्रवरात्रितगात्रसुसम्भेः मत्सरतापविशेषनिपीडितबाह्यमतेश्च कथञ्चिदमेयम् त्वां भजतो मम देहि दयाघन हे हनुमत्स्वपदाम्बुजदास्यम् संसृतिवृक्षमनेकशताघनिदानमनन्तविकर्मसुशाखम् दुःखबलम् करनादिपलाशमनङ्गसुपुष्पमचिन्त्य सुमूलम् तम् ह्यधिरुह्य हरे पतितम् शरणागतमेव विमोचय मूढम् त्वां भजतो मम देहि दयाघन हे हनुमत्स्वपदाम्बुजदास्यम्
संसृतिपन्नगवक्त्रभयङ्करदंष्ट्रमहाविषदग्धशरीरम् प्राणविनिर्गमभीतिसमाकुलमन्धमनाथमतीव विषण्णम् मोहमहाकुहरे पतितम् दययोद्धरमावजितेन्द्रियकामम् त्वाम् भजतो मम देहि दयाघन हे हनुमत्स्वपदाम्बुजदास्यम् इन्द्रियनामकचौरगणैर्हृततत्त्वविवेकमहाधनराशिम् संसृतिजालनिपातितमेव महाबलिभिश्च विखण्डितकायम् त्वत्पदपद्ममनुत्तममाश्रितमाशु कपीश्वर पाहि कृपाणो त्वाम् भजतो मम देहि दयाघन हे हनुमत्स्वपदाम्बुजदास्यम् ब्रह्ममरुद्गणरुद्रमहेन्द्रकिरीटसुकोटिलसत्पदपीठम् दाशरथिम् जपति क्षितिमण्डल यशनिधाय सदैव हृदब्जे तस्य हनूमत एव शिवङ्करमष्टकमेतदनिष्टहरम् वै यः सततम् हि पठेत् स नरो लभते च्युतरामपदाब्जनिवासम् श्रीहनुमन्मङ्गलाष्टकम् वैशाखमासकृष्णायाम् दशमी मन्दवासरे पूर्वभात्रा सुजाताय मङ्गलम् श्रीहनुमते उरुगौरसपूर्णाय फलापूपप्रियाय च नानामाणिक्यहस्ताय मङ्गलम् श्रीहनुमते सुवर्चलाकळत्राय चतुर्भुजधराय च उष्ट्रारूढाय वीराय मङ्गलम् श्रीहनुमते दिव्यमङ्गलदेहाय पीताम्बरधराय च तप्तकाञ्चनवर्णाय मङ्गलम् श्रीहनुमते भक्तरक्षणशीलाय जानकीशोकहारिणे जगत्पावकनेत्राय मङ्गलम् श्रीहनुमते पम्पातीरविहाराय सौमित्रिप्राणदायिने सृष्टिकारणभूताय मङ्गलम् श्रीहनुमते रम्भावनविहाराय सुखत्मातटवासिने सर्वलोकैककण्ठाय मङ्गलम् श्रीहनुमते पञ्चाननाय भीमाय कालनेमिहराय च कौण्डिन्यगोत्रजाताय मङ्गलम् श्रीहनुमते हनुमते रामदूताय नमः। ॐ ऐं ह्रीं श्रीं हनुमते रामदूताय नमः। ॐ ऐं ह्रीं श्रीं हनुमते रामदूताय नमः।